आद्यन्तमङ्गलमजातसमानभावम् आर्यं तमीशमजरामरमात्मवेदं पञ्चाननं प्रबलपञ्चविनोदशीलं सम्भावये मनसि शङ्करमम्बिकेशम्। अद्य संस्कृतसप्ताहम् उपलक्ष्य आयोजितायाम् अस्यां सभायां विराजमानेभ्यः महाराजेभ्यः विद्वद्वरेभ्यः यथायोग्यं प्रणामादिकं विनिवेद्य कुमारसम्भवस्य परिचयः इति विषयम् आधारीकृत्य संक्षेपेण किञ्चित् वच्मि। कुमारसम्भवस्य कर्ता कालिदासः इति सर्वेषां विदितमस्ति। तस्य देशकालादिविषये ह्यः चर्चा विहिता अस्ति, अतः अद्य तस्य विषये आलोचना न क्रियते। तस्य देशः आसीत् उज्जयिनी, कालश्च क्रिस्ताब्दप्रथमशतकम् इति। कालिदासस्य विषये काचित् कथा प्रवर्तिता अस्ति। पूर्वं कालिदासः मन्दमतिः आसीत्। यस्य वृक्षस्य उपरि आरूढः तस्यैव छेदनं करोति स्म। पुरा कदाचित् कस्यचित् कुत्रचित् च विद्योत्तमा नाम काचित् महिला सर्वान् विदुषः पराजितवती। तदा सर्वे विद्वांसः असूया ईर्षया कालिदासेन सह तस्य विवाहं कारितवन्तः। एकदा एकद्युः प्रासादे उभौ आरूढौ आस्तां। तदा अधः उष्ट्रसमूहाः गच्छन्तः आसन्। विद्योत्तमया पृष्टा कालिदासः पृष्टः यत् अधः के गच्छन्ति। कालिदासः उष्ट्रसमूहाः गच्छन्ति इत्युक्तौ उष्ट्रसमूहाः गच्छन्ति इति उक्तवन्तः। तदा पत्न्या परिहासः कृतः एवं क्रोधात् प्रासादात् अधः पातितवती। पुनः स देव्याः काल्याः पादयोः पतितः। काली तदा सन्तुष्टा जाता। ततश्च वरं प्रार्थयतु इति उक्तवती। तदा स कथयति यत् विद्या उपरि अङ्गुलीप्रदर्शनेन प्रदर्शयति विद्या इति। तदा काली तथास्तु इति उक्तवती। ततः परं गृहप्रवेशार्थं यदा सः समुपस्थितः तदा विद्योत्तमया कः अस्ति इति पृष्टः सति अस्ति कश्चित् वाग्विशेषः इति वाक्यं प्रयुक्तम्। एवं श्रूयते अस्ति इत्यनेन कुमारसम्भवस्य, कश्चित् इत्यनेन मेघदूतस्य, वाग् इत्यनेन रघुवंशस्य प्रारम्भः जातः। कुमारसम्भवस्य मङ्गलाचरणम् अस्ति उत्तरस्यां दिशि तत् परम् आगच्छति। कश्चित् मेघदूतस्य, कश्चित् कान्तावीरः गुरुना एवं प्रकारेण आरम्भः अस्ति। रघुवंशे वागर्थाविव सम्पृक्तो वागर्थः प्रतिपत्ते एवं आरम्भः अस्ति। महाकाव्यलक्षणं पूर्वस्मिन् दिवसे तुहिनाग्रजेन साहित्यदर्पणम् आधारीकृत्य महाकाव्यस्य लक्षणं प्रतिपादितम् आसीत्। तस्य लक्षणम् अधुना न आलोच्यते। मया अत्र दण्डिनः काव्यादर्शम् आधारीकृत्य लिखितमस्ति, परन्तु समानमेव अस्ति इति कृत्वा न आलोच्यते। केवलं समन्वयं करोमि। सर्गबन्धः महाकाव्यम् उच्यते। तस्य लक्षणम् आशीर्नमस्क्रिया वस्तु निर्देशो वापि तन्मुखम्। अत्र इतिवृत्तं सर्गबन्धतया निबद्धमस्ति। पुनः आशीर्नमस्क्रिया वस्तुनिर्देशेन आरम्भः भवेत्। कुमारसम्भवस्य मङ्गलाचरणं वस्तुनिर्देशात्मकम् अस्ति। कुमारसम्भवस्य मङ्गलाचरणं वस्तुनिर्देशात्मकम् अस्ति। हिमालयरूप वस्तुनिर्देशः क्रियते अत्र। पुनः कविः ऋषिः इत्युक्तं। दर्शनवान् ऋषिः भवति। ऋषिश्च अलौकिकपदार्थान् लोकसामान्यतया आत्मनि साक्षात्कारं करोति। अतः यत्किमपि कल्पनं कृत्वा लिख्यते च तत् काव्यं न भवति। इतिहासकथोद्भूतम् अर्थात् इतिहासकथाम् आधारीकृत्य एव प्रवर्तितं स्यात्। अत्र कुमारसम्भवे या कथा वर्तते तत् शिवमहापुराणात्, स्कन्दपुराणात्, महाभारतस्य
वनपर्वाच्च संगृहीतमस्ति। अतः इतिहासकथोद्भूतम् इति यदस्ति तत् समन्वेति। चतुर्वर्गफलायत्तं चत्वारः वर्गाः भवेयुः। धर्म अर्थ काम मोक्षाः। काव्यात् धर्मप्राप्तिः भगवन्नारायणचरणारविन्दस्तवादिना भवति इति साहित्यदर्पणकारैः उक्तम्। अत्र शिवस्य स्तवनेन ब्रह्मणः स्तवनेन पार्वत्याः तपसः वर्णनेन च धर्मरूप विचारेण धर्मप्राप्तिः भवति। काव्यात् अर्थप्राप्तिः कथं भवति इति प्रत्यक्षसिद्ध अस्ति। कामप्राप्तिश्च अर्थद्वारैव, धर्मप्राप्तिश्च एतज्जन्यधर्मफलस्य अनुसन्धानात् भवति। एवं चतुरोदात्तनायकं धीरोदात्त धीरोद्धत धीरो प्रशांत धीर ललित इति चत्वारः नायकप्रभेदाः भवन्ति। अत्र च कुमारसम्भवे एवं प्रक्षिप्त एवं आलोचना वर्तते यत् 8 सर्गाः केचन वदन्ति, केचन च 17 सर्गाः वदन्ति। अत्र येषां मते 8 सर्गाः, तेषां मते धीरोदात्तः कुमार शिवः नायकः अस्ति। येषां मते 17 सर्गाः, तेषां मते कुमारः नायकः। एवं अत्र नगरार्णवशैलर्तु चंद्रार्कोदय वर्णनैः उद्यानन सलिलक्रीडा मधुपान रथोत्सवैः एतेषां वर्णनं स्यात्। तत्र विप्रलम्भैर्विवाहैश्च कुमारोदय वर्णनैः मन्त्रदूतप्रयाणाजि नायकाभ्युदयैरपि विप्रलम्भशृङ्गारस्य वर्णनं स्यात्। यतोहि न विना विप्रलम्भेन शृङ्गारः स्पुष्टिमर्हति। विप्रलम्भशृङ्गारस्य वर्णनं विना संभोगशृङ्गारः सम्यक् न प्रतिपाद्यते। शूद्रकेनापि मृच्छकटिके उक्तं सुखं हि दुःखान्यनुभूय शोभते घनान्धकारेष्विपदीप दर्शनं सुखात्तु यो याति नरो दरिद्रतां धृतशरीरेण मृतस्य जीवति। अर्थात सुखानि दुःखानि अनुभूय एव शोभते। अत्र पुनः सर्वत्र भिन्न वृत्तान्तैरुपेतं लोकरञ्जकं काव्यं कल्पान्तरस्थायि जायते सदलङ्घति। सर्वत्र अंतिम श्लोकः भिन्न छन्दसा रचितं स्यात्। यथा कुमारसम्भव महाकाव्ये प्रथम सर्गे 60 श्लोकाः सन्ति। तत्र 59 श्लोकपर्यन्तम् आदितः उपजातिछन्दसा श्लोकः रचितः। अन्तिमछन्दः मालिनी छन्दसा विरचितः। न्यूनमप्यत्र यैः कश्चित् अंगैः काव्यं न दुष्यति यद्युपात्तेषु सम्पत्तिराराधयति तद्विदः। एवं ये अत्र वर्णितः नगरार्णवशैल इत्यादिषु यदि एकः वा अन्येषां वर्णनं न क्रियते तथापि तत् काव्यं न दुष्यति यदि रसपोषः सम्यक् अस्ति। तत्र रसपोषः सहृदयान् आह्लादयति चेत् तदा तत् काव्यं न दुष्यति। एवं महाकाव्यलक्षणम् उक्त्वा कुमारसम्भवस्य परिचयः क्रियते। एतद् आदौ ह्यः उक्तमस्ति काव्यस्य 2 भेदौ दृश्यकाव्यं श्रव्यकाव्यं। श्रव्यकाव्यस्य भेदः अस्ति पद्यकाव्यं, तत्र भेदः आसीत् महाकाव्यं। कुमारसम्भवं महाकाव्यकोटौ अन्तर्भवति। अत्र सर्गसङ्ख्या केषाञ्चित् मते 8, केचन 17। अलङ्काराः उपमा उत्प्रेक्षा यमक अनुप्रासादयः अलङ्काराः सन्ति। छन्दः उपजातिछन्दः वंशस्थं छन्दः वसन्ततिलकम् एवं रथोद्धता इत्यादयः सन्ति। छन्दः रसः अस्ति शृङ्गाररसः, गुणः माधुर्यं गुणः अस्ति। उपजीव्यम् अत्र कुमारस्य जन्म वर्णितमस्ति। नायकः अत्र शिवः। उत्सः शिवमहापुराणं, स्कन्दमहापुराणं, महाभारतस्य वनपर्व। प्रसिद्धा टीका सञ्जीविनी, टीकाकारः मल्लिनाथः। अपरा अपि एका टीका लभ्यते, पञ्जिका टीका, या वल्लभदेव कृता। तत्र 8म सर्गपर्यन्तम् एव टीका लभ्यते, अतः एव विवादास्पदं स्थानमस्ति। कुमारसम्भवस्य प्रथमः सर्गः। अत्र श्लोकसङ्ख्या अस्ति 60। मुख्यविषयः उमायाः उत्पत्तिः। छन्दः उपजातिः मालिनी। अत्र मङ्गलाचरणेन सर्गस्य आरम्भः भवति। ततः 17 श्लोकैः हिमालयवर्णनं प्राप्यते। हिमालयमेनयोः परिणयः, कथं पार्वती हिमालयमेनयोः गर्भादेव समुत्पन्ना इति चेत् तत्र एका कथा वर्तते। पुरा दक्षकन्या सती योगेन देहं त्यक्तवती। कुतः इति चेत् दक्षः यज्ञे शिवं न आमन्त्रितवान् इत्यर्थं।
तत्र एकः श्लोकः अस्ति, अथापमानेन पितुः प्रयुक्ता दक्षस्य कन्या भवपूर्वपत्नी सती सती योग विशिष्ट देहा ताम जन्मने शैलवधूं प्रपेदे। एवं पार्वत्याः जन्म उमा इति नाम्नः उत्पत्तिः। उमा इति कथं नामकरणं जातमिति चेत् तपसाचरणार्थं यदा पार्वती गन्तुं प्रयतते तदा मात्रा सा वारिता, परन्तु केन वारिता? उ मा गच्छ एवं प्रकारेण वारिता। ततः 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 प्रभृति तस्य उमा इति नामकरणं जातम्। ततः परं तत्र पार्वत्याः सौन्दर्यवर्णनमस्ति। ततः परं पार्वत्याः शिवस्य सेवा। नारदः आगत्य कथयति यत् शिव एव अस्य पतिः भविता। ततः परं हिमालयः ससखीं पार्वतीं तपसार्थं प्रेषितवान्। तदा तत्र समाधिविघ्नभूतां पार्वतीं शिवः न वारितवान्। कथमिति चेत् शिवः धीरः। तत्र उक्तमस्ति, प्रत्यर्थिभूतामपितां समाधेः शुश्रूषमाणां गिरिशोऽनु मेने विकारहेतौ सति विक्रियन्ते येषां न चेतांसि त एव धीराः। एवं प्रथमसर्गस्य समापनं भवति। कुमारसम्भवस्य द्वितीयः सर्गः। अत्र श्लोकसङ्ख्या अस्ति 64। मुख्यविषयः ब्रह्मणा सह देवानां साक्षात्कारः। अत्र मुख्यछन्दः अनुष्टुप् छन्दः, अन्तिमं छन्दः अस्ति मालिनी। अत्र विषयाः सन्ति देवानां ब्रह्मण समीपगमनं, तारकासुरस्य अपराजयत्वं, नभस्थितस्य सूर्यस्य दर्शनम् अस्माभिः द्रष्टुं न शक्यते, परन्तु 12 आदित्याः अपि तस्य प्रकोपात् तत्र स्थिताः, चित्रार्पिताः इव स्थिताः। चन्द्रः 16 कलाभिः तां सर्वदा सेवते स्म। वासुकिः ज्वलता मणिना शिखया सर्वदा निशि तत्प्रसादम् अदीपयत्। एवं तस्य प्रभावः आसीत्। तथापि भुवनत्रयं स अवमर्दयत्। उच्यते साम्यत् प्रत्युपकारेण नोपकारेण दुर्जनः। दुर्जनः कस्यापि उपकारं कृत्वा न अपकारं कृत्वैव शाम्यति। एवं ब्रह्मा तारकासुरस्य नाशोपाय कथनं। ब्रह्मा साक्षात् तं हन्तुं न पारयति। कुतः इति चेत् सः कथयति, इतः स दैत्यः प्राप्तश्रीर्नेत एवार्हति क्षयं विषवृक्षोऽपि संवर्ध्य स्वयं छेत्तुम् असाम्प्रदम्। ब्रह्मा तारकासुरं वरं प्रदत्तवान्, तथापि तस्य नाशः तेन न युक्तः, यतोहि तेन सह वर्धितः। एवं द्वितीयसर्गस्य समापनं भवति। तृतीयसर्गः। अत्र 67 श्लोकाः सन्ति। मुख्यविषयः अस्ति मदनदहनं, छन्दः वंशस्थं मालिनी च। इन्द्रेण कामदेवस्य आह्वानम्। अन्यविषयाः शिवस्य उपरि कामदेवस्य बाणप्रयोगः। यदा शिवस्य उपरि कामदेवः बाणप्रयोगं करोति तदा शिवः धीरः, तथापि किञ्चित् धैर्यच्युतिः तस्य जाता। कालिदासः वर्णयति, हरस्तु किञ्चित् परिलुप्तधैर्यः चन्द्रोदयारम्भ इवाम्बुराशिः उमामुखे बिम्बफलाधरोष्टे व्यापारयामास विलोचनानि। क्षणमेव इन्द्रियं निगृह्य स तस्य शापं ददाति। क्रोधं प्रभोसं हरसं हरेति यावत् किरखे मरुतां चरन्ति तावत्स वह्निर्भवनेत्र जन्मा भस्मावशेषं मदनं चकार। यावत् देवानां वारणध्वनिः शिवं वारयितुं प्रवर्तते तावत् भवनेत्रेण अस्य नाशः सञ्जातः। एवं तृतीयसर्गस्य समापनं। चतुर्थसर्गः। अत्र श्लोकसङ्ख्या अस्ति 46। मुख्यविषयः रतिविलापः, छन्दः वियोगिनी पुष्पिताग्रा च। अन्यविषयाः भस्मीभूतं पतिं दृष्ट्वा रतेः विलापः, ततः स देहत्यागं कर्तुम् उद्यतां रतिं प्रति आकाशवाणी आगच्छति यत् कथं कामदेवस्य दाहः जातः। पुरा ब्रह्मा सरस्वतीं सृष्टवान्, परन्तु कामदेवः किं कृतवान्, तस्यैव उपरि कामबाणस्य प्रयोगं कृतवान्। तदा कामप्रभावात् प्रजापतिः स्वसुतायाम् अभिलाषम् अकरोत्, परन्तु इन्द्रियाणि निगृह्य तम् अभिशप्तवान्। परम अनुनीते सति यदि तपसा पार्वत्या अभिमुखीकृतः हरः पार्वतीं परिणेष्यति तदा स्मरं स्वेन वपुषा शिवः उज्जीवयिष्यति इति शापावधिं प्रदत्तवान्। एवं चतुर्थसर्गस्य समापनं। पञ्चमसर्गः। अत्र 86 श्लोकाः सन्ति। अत्र मुख्यविषयः
पार्वत्याः तपसः फलप्राप्तिः। पार्वत्या स्वस्य रूपस्य निन्दनं यदा कामदाह जातः तदा मार्गान्तरं नास्ति इति पार्वती चिन्तितवती। नारीणां सौन्दर्यस्य फलं भर्तृसौभाग्यमेव। यदि सा चारुता सौभाग्यफला न भवति तेन रूपेण किम्? अतः पार्वती पिनाकिना दग्धं मनोरथं दृष्ट्वा स्वं रूपं निनिन्द। तत्र कालिदासेन वर्ण्यते, तथा समक्षं दहता मनोभवं पिनाकिना भग्न मनोरथा सति निनिन्द रूपं हृदयेन पार्वती प्रियेषु सौभाग्यफला हि चारुता इति। अत्र पार्वत्याः अपर्णा इति नामकरणं कथं जातं तस्य वर्णनं प्राप्यते। एवं तपः आचरति यत् सा पर्णमपि भोक्तुं नैच्छत्। ततः परं देवाः ऋषयः तस्य अपर्णा इति नामकरणं कृतवन्तः। ब्रह्मचारिणा पार्वत्याः परीक्षणं। ब्रह्मचारी आगत्य पार्वती समीपे शिवस्य निन्दनं करोति, तथापि सा बहु निन्दिता अपि मार्गात् न स्खलिता। कथयति सा, अलं विवादेन श्रुतस्त्वया तथाविधस्तावदशेषमस्तु सः ममत्र भावैकरसं मनस्थितं न कामवृत्तिर्वचनीयमक्षते। तथापि ब्रह्मचारी पुनः किंचित वक्तुं प्रयतते, स सखी द्वारा निवारयति। निवार्यतामालि किमप्ययं बटुः पुनर्विवक्षुः स्फुरितोत्तराधरः न केवलं यो महतोपभाषते शृणोति तस्मात् अपि यस्य पापभाक्। यः महताम् अपभाषणं करोति सः पापभाक् न भवति, अपितु यः शृणोति सोऽपि पापभाक् भवति। अतः पुनः शिवस्य स्वरूपेण प्रकटनं। पार्वत्याः फललाभः, शिवस्य लाभः जातः। शिवः प्रतिश्रुतिं प्रददाति, अद्य प्रभृत्यवनतांगी तवास्मि दासः क्रीतस्तपोभिरिति वादिनि चन्द्रमौलो अह्नाय सा नियमजं कलममुत्ससर्ज क्लेशः फलेन हि पुनर्नवतां विधत्ते। यदि क्लेशः क्रियते तदा यदि फललाभः भवति तत् सः क्लेशः नवतां विधत्ते। एवं अत्र तपस गीतायां यथा वर्णितमस्ति, समं काय शिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन्। तपसः आचरणं कथं कर्तव्यम्? अत्र पार्वती तथा करोति। तस्मात् जलस्य धारा यदा तस्याम् उपरि पतिता तदा कीदृशी अवस्था जाता इति अत्र वर्ण्यते। स्थिताः क्षणं पक्ष्मसुपताडिताधराः पयोधरत्सेध निपातचूर्णिताः बलीषु तस्या स्खलिताः प्रपेदिरे चिरेण नाभिं प्रथमोद बिन्दवः। कुमारसम्भवस्य षष्ठः सर्गः। अत्र श्लोकसङ्ख्या अस्ति 95। मुख्य विषयः अस्ति उमाप्रदानं, छन्दः अनुष्टुप् पुष्पिताग्रह च। विषयाः सप्तर्षिद्वारा हिमालयं प्रति पार्वत्योः परिणयवार्ता प्रेषणम्। शिवः सन्तुष्टः, अतः तेनैव सह गच्छामि इति नास्ति। सः शिवं वदति पितरौ अडमन्यताम् इति। तदा सप्तर्षिद्वारा हिमालयं प्रति शिवपार्वत्योः प्रेषणम्। अत्र शिवपार्वत्योः परिणयस्य फलविषये हिमालयस्य अवबोधनं। यदि तयोः विवाहः भवति तर्हि के लाभाः भवन्ति? तत्र उच्यते कुलप्रतिष्ठा भविष्यति। हिमालयस्य यत् कुलमस्ति तस्य प्रतिष्ठा भविष्यति यदि शिवेन सह विवाहः भवति। पुनः जगतः पिता तु शिवः अस्ति एव। यदि पार्वत्या सह विवाहः भवति तदा पार्वती जगतः माता भवति। एवं विश्वगुरोः गुरुस्थानं, शिवः विश्वगुरुः अस्ति, तस्याः श्वशुरः भवति हिमालयः, तर्हि सः विश्वगुरोः अपि गुरुः भवति। एवं लाभाः भवन्ति। ततः हिमालयस्य सम्मतिप्रदानम्। अत्र एकः विषयः उल्लेखनीयः, सञ्चारी ये भावाः सन्ति ते स्वशब्देन न उल्लेखनीयाः। कालिदासः अत्र वर्णयति, अनुरूपः वरः भवति चेत् कन्याः आनन्दमनुभवन्ति। अत्रापि तच्चित्रं समाजे परिदृश्यते। अत्रापि पार्वती पार्श्वे स्थिता सती सर्वं श्रुतवती, एवं लज्जाम् अनुभवति। परन्तु लज्जा बोधनीया, परन्तु लज्जा शब्देन न बोधनीया। कालिदासः बोधयति, एवं वादिनि देवर्षौ पार्श्वे पितुरधोमुखी लीलाकमलपत्राणि गणयामास पार्वती। अत्र लीलाकमलपत्राणि गणयामास पार्वती इत्यनेन लज्जा प्रकटी भवति। कुमारसम्भवस्य सप्तमः सर्गः। श्लोकसङ्ख्या अस्ति 95। मुख्यविषयः शिवपार्वत्योः परिणयः। छन्दः उपजातिः अन्तिमं छन्दः मालिनी। अत्र शिवस्य शृङ्गारवर्णनमस्ति, शिवपार्वत्योः विवाहवर्णनं,
कामदेवस्य पुनः शरीरधारणम् आसीत् वरः वरः आसीत् यत् शिवः एव तम् उज्जीवयिष्यति अत्र तस्य पुनः शरीरधारणं भवति पुनः बाणप्रयोगाय अनुमति प्रदानं क्रियते यतोहि तयोः सम्बन्धादेव कुमारस्य उत्पत्तिः भवति। एवं अष्टमः सर्गः अत्र शिवपार्वत्योः संभोगः परिणीतः अस्ति छन्दः अस्ति रथोद्धता मालिनी च अत्र श्लोकाः न उच्यन्ते अत्र अधिकजिज्ञासवः ये सन्ति ते कुमारसम्भवस्य अष्टमः सर्गं पश्येयुः। कुमारसम्भवस्य नवमः सर्गः अत्र श्लोकसङ्ख्या अस्ति 53 मुख्यविषयः अस्ति कैलासगमनं छन्दः अस्ति उपजाति पुष्पिताग्रः च अन्य विषयाः ये सन्ति अग्निदेवस्य कपोतरूपेण शिवपुरागमनं नाम संभोगे लीनः शिवः उद्देश्य विवाहस्य उद्देश्यं किम् आसीत् तदेव विस्मृतवान् तदा अग्निदेवः कपोतरूपेण शिवपुरम् आगच्छति पुनः संभोगविघ्नकारणात् पार्वत्याः शापप्रदानं संभोगे विघ्नं जनयति अग्निदेवः अतः पार्वती तम् शापं प्रददाति। शापः कः इति चेत् अत्र लिखितमस्ति त्वं सर्वभक्षो भवभीमकर्मा कुष्ठाभिभूतो नलधूमगर्भः इत्थं शशापाद्रिसुता हुताशं रुष्टा रतानन्दसुखस्य भङ्गात् रतानन्दसुखस्य भङ्गात् रुष्टा अद्रिसुता हुताशं शशाप त्वं सर्वभक्षो इत्यादिना। एवं पुत्रोत्पत्तये अग्निदेवस्य अनुरोधः शिवपार्वत्योः कैलासे प्रत्यागमनम्। कुमारसम्भवस्य दशमः सर्गः अत्र 60 श्लोकाः सन्ति मुख्यविषयः कुमारोत्पत्तिः छन्दः अनुष्टुप् छन्दः मन्दाक्रान्ता अन्तिमे विषयवस्तु अग्निदेवाय वीर्यप्रदानं वीर्यप्रभावोपशमनार्थं गङ्गायां स्नानं तत्र कृत्तिकः तपोप्रभावः एवम् आसीत् गङ्गासलिलानि अपि तप्तानि जातानि तदा तत्र कृत्तिकाः आगतवत्यः पुनः तासु रेतसञ्चारः जातः एवं विवाहात् पूर्वं गर्भधारणम् इति तु लोके न भवति अतः स शरवणे गर्भोत्सर्जनं कृतवत्यः एवं 6 मातृषु कुमारस्य उत्पत्तिः। कुमारसम्भवस्य 11 सर्गः अत्र 50 श्लोकाः सन्ति मुख्यविषयः कुमारस्य कैलासगमनं छन्दः उपजाति हरिणी च विषयवस्तु अत्र इन्द्रः गंगाम् आह्वयति गंगायाः स्तन्यपानं पुत्रदर्शनार्थं शिवपार्वत्योः आगमनं स्वसुतेन तयोः कैलासे प्रत्यागमनं कुमारस्य शिक्षाभ्यासः। कुमारसम्भवस्य 12 सर्गः अत्र 60 श्लोकाः सन्ति मुख्यविषयः इतः परं ये सर्गाः सन्ति ते कालिदासेन न रचिताः इति अनेके विश्वसन्ति अतः अत्र वर्णनमपि तथा न लभ्यन्ते। श्लोकसङ्ख्या अस्ति 60 मुख्यविषयः सैनापत्यवर्णनं छन्दः उपजातिः हरिणी च विषयवस्तु कुमारस्य साहाय्यार्थं देवानां प्रार्थना देवः आगत्य शिवं प्रार्थयति यद् कुमारं युद्धार्थं प्रेषयतु इति। कुमारसम्भवस्य 13 सर्गः अत्र श्लोकसङ्ख्या अस्ति 51 मुख्यविषयः कुमारसैनापत्याभिषेकः छन्दः उपजातिः अन्तिमं मालिनी अत्र युद्धार्थं शिवस्य अनुमतिप्रदानम् इन्द्रकार्तिकयोः मित्रत्वं तारकासुरेण विध्वस्तानां प्रदेशानां दर्शनम्। एवं 14 सर्गः श्लोकसङ्ख्या अस्ति 51 मुख्यविषयः देवसेना प्रयाणं छन्दः उपजातिः मालिनी अन्तिमं विषयवस्तु देवासुरयुद्धस्य प्रस्तुतिः रणक्षेत्रं प्रति देवानां गमनं। कुमारसम्भवस्य 15 सर्गः अत्र श्लोकसङ्ख्या अस्ति 53 मुख्यविषयः देवासुन सैन्यसङ्घट्टः समूहः छन्दः उपजातिः शार्दूलविक्रीडितम् अन्तिमं छन्दः। अतः कार्तिकेयस्य युद्धक्षेत्रं प्रति गमनं युद्धक्षेत्रवर्णनं कार्तिकेयस्य आगमने सति युद्धक्षेत्रस्य का परिस्थितिः जाता तस्य वर्णनम् अत्र प्राप्यते। कुमारसम्भवस्य 16 सर्गः अत्र 51 श्लोकाः सन्ति मुख्यविषयः देवासुरसैन्यसङ्ग्रामः छन्दः अनुष्टुप् छन्दः हरिणी अन्तिमे विषयवस्तु देवासुरयोः युद्धवर्णनम्। एवं 17 सर्गः अस्ति तत्र 55 श्लोकाः सन्ति मुख्यविषयः तारकासुरवधः छन्दः वसन्ततिलकम् अन्तिमं मालिनी
अत्र तारकासुरस्य युद्धक्षेत्रे आगमनम् एवं मायायुद्धस्य प्रारम्भः, कार्तिकेयस्य अस्त्रेण तारकासुरस्य वधः, स्वर्गराज्यस्य इन्द्राय प्रत्यर्पणम्। अत्र अनेन श्लोकेन स्वर्गस्य आरम्भः भवति। काव्यस्यापि अन्तिमः श्लोकः अस्ति, इति विषमसरारेः सूनुना जिष्णुनाजौ त्रिभुवनवरशैले प्रोद्धृते दानवेन्द्रे बलरिपुरथनाकस्याधिपत्यं प्रपद्य व्यजयत सुरचूडा रत्नघृष्टाग्रपादः। अन्तिमः श्लोकः अस्ति एतत्। अत्र अलङ्कारप्रयोगः, अत्र यमकालङ्कारस्य प्रयोगः वयं द्रष्टुं शक्नुमः। अथावमानेन पितुः प्रयुक्ता दक्षस्य कन्या भवपूर्वपत्नी सती सती योग विशिष्ट देहा ताम जन्मने शैलवधुं प्रपेदे। अत्र सती सती इति द्वयोः प्रयोगः कृतः। अत्र भिन्नः अर्थः अस्ति। यमकालङ्कारस्य यद् लक्षणमस्ति तद् अत्र सम्यक् सङ्गच्छति। अनुप्रासः, अनर्घ्यमर्घ्येन तमद्रिनाथः स्वर्गौकसामर्चितमर्चयित्वा आराधयानास्य सखी समेतां समादिदेश प्रयतां तनूजाम्। अत्र अनर्घ्यमर्घ्येन इति आवृत्तिः जाता, अतः अत्र अनुप्रासः अलङ्कारः अस्ति। उपमा, तं वीक्ष्य वे पतुमती सरसाङ्गयष्टिर्निक्षेपणाय पदमुद्धृतवन्ति मार्गाचलव्यतिकराकुलितेव सिन्धुः शैलाधिराजतनया नययौ न तस्थौ। अत्र उपमालङ्कारस्य प्रयोगः अस्ति। मार्गाचलव्यतिकराकुलितेव सिन्धुः उत्प्रेक्षा, अत्र अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः पूर्वापरौ तोयनिधि बगाह्य स्थितः पृथिव्या इव मानदण्डः। अत्र हिमालयं पृथिव्याः मानदण्डत्वेन परिकल्पितमस्ति, अतः अत्र उत्प्रेक्षालङ्कारः अस्ति। कुमारसम्भवस्थाः काश्चन सूक्तयः सन्ति। एको हि दोषो गुणसन्निपाते निमज्जतीन्दोः किरणेष्विवाङ्कः विकारहेतौ सति विक्रियन्ते येषां न चेतांसिता एव धीराः। एवं अन्याः सूक्तयः सन्ति। एवं संक्षेपेण महाकाव्यस्य परिचयं कारयित्वा विरमामि विस्तरात्। धन्यवादः।